सर्वे संकंच चक्रम ददतु भैरम दक्षिणे सव्यस्तं वन्दे लक्ष्मीं नृसिंहं प्रचुरमभयदं भक्तलोकैकमञ्चं ओर्जेत्वा वायुवस्तो वायुवस्तः देवो वस्सवितां प्रार्पयति श्रेष्ठतमाय कर्मणे आप्यायित्वा मग्नया देवाग्मुच्चस्पति भयस्पतिं प्रजापतिरणमेवायक्ष्मावस्तेन ईशनमागसकं च रुद्रस्येति परिभोगणन्तो ध्रुवा अस्मिन् वर्गे जमानस्य पशून् पायीं हरि ओम अग्नयायाकविते ऋणाना अव्यदाते नियोता चक्षुभरिगिषीं हरि ओम सन्नो देवी रविश्रय आपो भवन्तु भीतये संयो रविस्रवन्तनाम् ओम राजाधिराजाय प्रसख्य साकिने नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिवि वचक्षुराततं तद्विप्रासोपपन्नवो चाकृभागं सत्समन्तते विष्णोर्यत् परमं पदम् ओम प्रतिगृह्णामि ब्राह्मणानां सर्वेषां भक्तजनानां च ఈ పోస్ట్ నచ్చితే లైక్ కొట్టండి లేదంటే కామెంట్ చేయండి బట్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి